Janaki Sharanacharya ji is the Dean Faculty of Darshana in Sri Somnath Sanskrit University. He is going to talk about Bhamati's enunciation on karma. Bhamati Drushtya Karmanam Upayogaha. I will give a brief introduction of the stalwart scholar, such a senior and big figure as Janaki Sharanacharya. Is the Dean of Faculty of Darshana in Sri Somnath Sanskrit University. Dr. Janaki Sharanacharya was born on the 5th of August 1985 in Jodhpur, Rajasthan. He is a distinguished scholar in the field of Sanskrit and Advaita Vedanta. He completed his education with a BA Honours in Sanskrit in 2007. His academic journey continued with the achievement of Shastri in Vedanta Darshana in 2010 and an Acharya in Advaita Vedanta in 2012 from Central Sanskrit University, Sringeri campus, formerly Rashtriya Sanskrit Sansthan, Sringeri campus. His academic excellence was further recognized when he secured UGC NET in JRF in 2011, followed by UGC NET in 2013. He earned his PhD in Advaita Vedanta in 2016 with a thesis titled An Edition and Critical Study of Kaivalya Deepika with own Prabha commentary of Krishna from Sri Somnath Sanskrit University, Veeraval, Gujarat. With over a decade of teaching experience at both undergraduate and postgraduate levels, he has been a valuable contributor to the field of Sanskrit studies. He served as a guest lecturer at Central Sanskrit University, Vedavyas campus, Palahar. At present, he is working as assistant professor at Sri Somnath Sanskrit University, Veeraval, Gujarat. From 2014, Dr. Acharya has held administrative positions including Dean of the Faculty of Darshana at Sri Somnath Sanskrit University from 2014 to 2017 and now 2023 to till date. Dr. Acharya's contributions extend to research and publication. He has presented 39 research papers at various conferences, seminars, workshops, and symposia. Additionally, he has attended 16 workshops and training programs and organized 23 conferences and seminars. He has authored, edited 13 books and published 22 research papers, articles in journals, and 17 chapters in books. He has also served as the editor of Samjyoti and Shodhjyoti, the UGC CARE listed research journals of Sri Somnath Sanskrit University. Furthermore, Dr. Acharya has been actively involved in research projects guiding MPhil and PhD scholars and delivering 81 invited lectures at conferences, seminars, and workshops. He has received several prestigious awards including H.J. Jindal Trust Gold Medal, Lekhan Visharad, and Bharat Gaurava Pandit K.S. Ramaswamy Shastri National Award, among others. His dedication and commitment to the field of Sanskrit and Advaita Vedanta make him a renowned scholar. Over to you, Dr. Acharya. श्री गुरुभ्यो नमः भवानी शंकरो वंदे श्रद्धा विश्वास रूपिणो याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तस्तमीश्वरम् श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वंदे भगवन्तो पुनः पुनः। तत् आभासीय माध्यमेन समायोजिते अस्मिन् परिसंवादाख्ये कार्यक्रमे वाचस्पति मिश्राणां यत् कृतित्वम् अपि च दर्शनक्षेत्रे तेषां यत् महत् योगदानं वर्तते तदधिकृत्य अस्मिन् कार्यक्रमे प्रातः आरभ्य इदानीं पर्यन्तं ये आचार्याः अत्र उपातिष्ठन् अपि च विविधेषु विषयेषु स्वकीय गभीरं शास्त्र विचारं ते अत्र प्रास्तुवन् अतः तान् सर्वान् अपि विदुषः प्रणम्य इदानीम् अत्रैव मम परिचयं ये प्रदत्तवन्तः तादृशः आचार्यः नागराज पतुरी महाभागाः अन्ये च एतस्याः संस्थायाः सर्वेपि अधिकारिणः सर्वान् अपि प्रणम्य अहं यथामति यथाकालं भामतिकाराणां रीत्या वेदान्तदर्शने कर्मणां कथम् उपयोगः
अस्ति इति विषये किञ्चित् अहं वदामि। भामतीकाराणां परिचयः अपि च तेषां के ग्रन्थाः सन्ति, तेषां ग्रन्थानां किं वैशिष्ट्यं वर्तते, तेषु ग्रन्थेषु कथं विषयाणां निरूपणं वर्तते, अपि च बहुत्र भामतीकाराणां विषयनिरूपणे स्वातन्त्र्यम् एव वर्तते। स्वातन्त्र्यं नाम बहुत्र वेदान्तस्य एव विषयाणां निरूपणे बहुत्र भाष्यकारेण स्वतन्त्र एव पन्थाः अनुसृतः वर्तते। तत्र एकः एषः पन्था वर्तते वेदान्ते कर्मणां नाम यज्ञादिकर्मणां ब्रह्मविचारे वेदान्ते कथम् उपयोगः वर्तते, तेषां दृष्ट्या कर्मणां कियान् उपयोगः वर्तते, एकः सः विचारः वर्तते, तदधिकृत्य अहं विवक्षुः अस्मि। भवन्तः सर्वे जानन्ति एव यत् वेदान्तदर्शने ज्ञानम् एकमेव मोक्षस्य साक्षात् साधनं स्वीक्रियते। अतः एतादृशं ज्ञानाख्यं यत् साधनं वर्तते तत् परमपुरुषार्थस्य मोक्षस्य साक्षात् साधनमस्ति। अतः एतादृशं मोक्षाख्यं फलं साधयितुं ज्ञानं स्वातिरिक्तं किमपि अन्यत् न अपेक्ष्यते। तथापि वेदान्तदर्शने बहुत्र एवम् उच्यते कि इदं यत् ज्ञानं वर्तते तद् ज्ञानं स्वफलं मोक्षाख्यं स्वफलं जनयति, तत्र अन्यस्य अपेक्षां न करोति, किन्तु ज्ञानस्य उत्पत्तौ कर्मणः अपेक्षा वर्तते। अतः कर्म यद् भवति तत् कर्म संसारस्य हेतुः वर्तते। अपि च एतादृशः यः कर्मयोगः भवति सः कर्मयोगः संसारस्य निवर्तकः भवति। अतः श्रुतिः बहुत्र कर्मणाम् उपदेशमपि करोति, अपि च कर्मणाम् उपदेशं विधाय कथं तेभ्यः कर्मभ्यः निवृत्तिः स्यात् तदपि श्रुतिरेव उपदिशति। अतः अद्वैतवेदान्ते विशिष्य यदा वयं पश्यामः तदा एतादृशः बहवः पक्षाः आगच्छन्ति यत् ज्ञानं यद् वर्तते तद् ज्ञानं मोक्षाख्यं फलं तु साधयति, अपि च तत्र श्रुतयः अपि वर्तन्ते कि तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अयनाय। अतः इयं श्रुतिः साक्षात् कण्ठतः वदति कि मोक्षप्राप्तये ज्ञानव्यतिरेकेन अन्यः मार्गः नास्ति। अपि च अज्ञानस्य निवृत्तिः ज्ञानेन एव भवितुम् अर्हति। इत्युक्ते अधिष्ठानतत्त्वसाक्षात्कारमात्रेण एव अज्ञाननिवृत्तिः साधयितुं शक्यते इति नियमादपि मोक्षस्य ज्ञानेकसाध्यत्वं सिद्ध्यति। अपि च अज्ञानस्य ज्ञानेनैव विरोधात् कर्मणा विरोधाभावात् वर्तते। यथा रज्जु सर्पादिस्थले वयं पश्यामः, तस्मिन् नाम अधिष्ठानभूते सर्पवस्तूनि नाम यत्र रज्जुः वर्तते अधिष्ठानभूत रज्जुवस्तूनि यदा अयं सर्पः इति यदा ज्ञानं जायते तदानीमपि वस्तुतः तस्य आरोपितस्य सर्पस्य निवृत्तिः कदा भवति, यदा अधिष्ठानतत्त्वसाक्षात्कारः भवति, नाम तत्र रज्जुतत्त्वसाक्षात्कारः भवति, तदा रज्जुसर्पोपादान अज्ञानस्य तत्कार्यस्य रज्जुसर्पादिभ्रमस्य अपि च तद्भ्रमप्रयुक्तं यत् भयकम्पनादिकं वर्तते तस्यापि निवृत्तिः दृश्यते। अतः यत् अधिष्ठानतत्त्वसाक्षात्कारः यः वर्तते तत्तु ज्ञानात्मकः वर्तते। अतः ज्ञानम् एकमेव मोक्षस्य साधनमस्ति इति श्रुतयः वदन्ति। नापि अत्र वेदान्तदर्शने ज्ञानकर्मणोः समुच्चयः अपि स्वीक्रियते, उभयोः अपि तमः प्रकाशवत् विरोधात्। अपि अतः मोक्षस्य अव्यवहितं कारणं तु ज्ञानमेव इति सिद्ध्यति। अपि तथा च तरति शोकम् आत्मवित्
ब्रह्मविदाप्नोति परम, है ना, आत्मावारे द्रष्टव्यः, है ना, एतदेव अरे खलु अमृतत्वम् इत्येवं जातीयकाः श्रुतयः अपि केवलायाः विद्यायाः एव परमपुरुषार्थं श्रावयन्ति, है ना। कर्मणः मोक्षकारणं तु साक्षात् श्रुत्या एव निराकृतं वर्तते। तथा हि न कर्मणा न प्रजया धनेन इति श्रुतिः वदति, अपि च नास्त्यकृतः कृतेन, है ना, इति मुण्डकश्रुतिः अपि कर्मणः नाम मोक्षस्य साधनं कर्म नास्ति इति वदति। एवमेव महाभारते नाम स्मृतिषु अपि कर्मणा बध्यते जन्तुर्विद्यया च विमुच्यते इत्यादि स्मृतिरपि कर्मणः मोक्षकारणतां निराकरोति। अपि च यदि मोक्षस्य कर्मसाध्यत्वम् उच्यते, कर्मजन्यत्वम् उच्यते, तदा स च मोक्षः अनित्यः स्यात् इति ध्रुवम् आगच्छति। अपि च मोक्षस्य अनित्यत्वं सर्वैरपि मोक्षवादिभिः न अङ्गीक्रियते। मोक्षस्य नित्यत्वमेव सर्वैः मोक्षवादिभिः अङ्गीक्रियते। अतः एतादृशः यः नाम मोक्षः वर्तते, तादृशमोक्षरूपं फलम् अथवा तादृशः मोक्षः केवलं ज्ञानेनैव लभ्यते इति कृत्वा श्रुतिः साक्षात् ज्ञानम् एकमात्रमेव मोक्षस्य साधनम् इति उद्घोषयति। तर्हि पुनः प्रश्नः वर्तते, तर्हि वेदान्तेषु कर्मणाम् उपदेशः किमर्थं वर्तते? श्रुतिः तर्हि कुर्वन्नेवेह कर्माणि इत्यादि याः श्रुतयः वर्तन्ते, ताः श्रुतयः कर्मणां किमर्थम् उपदेशं कुर्वन्ति? अपि च यदि कर्म मोक्षस्य साधनं नास्ति, तर्हि कर्मणः वेदान्तेषु क्व उपयोगः वर्तते? कुत्र कर्मणाम् उपयोगः वर्तते तदपि वक्तव्यं भवति। कर्म व्यर्थम् अस्ति तदपि वक्तुं न शक्यते। अतः अपि च स्वयं श्रुतिरपि वदति, अपि च स्मृतिरपि, यथा भगवद्गीतायामपि स्वयं श्रुतिः वदति कि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। अतः योगिनः कर्म कुर्वन्ति, है ना, तत्र कर्म कुर्वन्ति नाम कर्मणः तत्र उपयोगः कर्म कुर्वन्ति इति वाक्यद्वारा इयं या स्मृतिः वर्तते, सा स्मृतिः नाम कर्मणाम् उपयोगं दर्शयति। नाम ज्ञानावस्थायामपि योगिनः ये सन्ति ते योगिनः कर्म कुर्वन्ति इति स्वयं स्मृतिः वदति। अतः तादृशकर्मणां यदि मोक्षं प्रति साधनत्वं न स्वीक्रियते, तर्हि तेषां कथम् उपयोगः वर्तते, अपि च कुत्र विनियोगः भवति कर्मणां, तद् किञ्चित् विचारणीयं भवति। तर्हि भवन्तः सर्वे जानन्ति यत् ब्रह्मसूत्र शाङ्करभाष्ये तत्र यदा अथातो ब्रह्मजिज्ञासा इति सूत्रभाष्ये ब्रह्मणः जिज्ञासां प्रस्तुत्य तद् जिज्ञासितं ब्रह्मणः जिज्ञासितस्य ब्रह्मणः लक्षणं किमस्ति तद् जन्माद्यस्य यतः इति सूत्रेण तत्र सूत्रकारेण प्रत्यपादि। तत्रैव नाम कर्मणः उपयोगः कुत्र वर्तते तदपि तत्र नाम कर्मणः उपयोगः साक्षात् विद्यायाः जनने उपयोगः वर्तते अथवा विविदिषा जनने उपयोगः वर्तते। एतद् सर्वम् एतादृशः विचारः वेदान्तेषु बहुत्र उपलभ्यते। अपि च एतादृशः ये सूक्ष्मः विचाराः वर्तन्ते तान् विचारान् आदाय एव वेदान्तेषु अपि बहवः प्रस्थानाः अपि तत्र सन्ति, अथवा बहूनि प्रस्थानानि, भामती प्रस्थानं भवतु वा, वार्तिक प्रस्थानं भवतु वा, विवरण प्रस्थानं भवतु वा। अतः बहुत्र एवं प्रक्रियायां सूक्ष्मः भेदः वर्तते। अपि च नाम एतस्मिन्नेव परिसंवादे कार्यक्रमे अस्माकं गुरुभिः गणेशेश्वरभट्टैरपि तद् उक्तमस्ति। नाम बहुत्र एवं भामतीकाराः एतादृश वेदान्तस्य ये सूक्ष्मविषयाः वर्तन्ते तेषां सूक्ष्मविषयाणां निरूपणे
तेषां स्वकीयं स्वतन्त्रं चिन्तनं वर्तते, अपि च तत् चिन्तनं वस्तुतः भाष्यविरुद्धम् अथवा श्रुतिविरुद्धम् इति तु कथमपि अस्माभिः कल्पयितुमपि न शक्यते, शङ्कितुमपि न शक्यते। अतः नाम सर्वत्र कथं भाष्यकारैः यत्र यत्र एतादृशाः विषयाः प्रतिपादिताः वर्तन्ते, ते सर्वेपि विषयाः भामतीकारैः क्रोडीकृताः वर्तन्ते, अपि च तान् सर्वान् अपि विषयान् क्रोडीकृत्य अत्यन्तं नाम प्रक्रियायां भेदः वर्तते, तथापि पश्यन्तु प्रक्रियायां भेदे सत्यपि साध्यं यद् वर्तते तत्र साध्यभेदः अत्र नास्ति। अतः एतेषां कर्मणाम् उपयोगः कथं वर्तते तत्र प्रसिद्धमेव वर्तते यत् अद्वैतवेदान्ते कर्मणां मोक्षसाधने कर्मणाम् उपयोगविषये तत्र मतभेदः दृश्यते। यथा कर्मणां विविदिशार्थत्वम् अस्ति इति भामतीकाराः वदन्ति, तथा हि ते एवं तत्र वदन्ति कि तमेतमात्मानं वेदानुवचनेन नित्यस्वाध्यायेन ब्राह्मणा विविदिशन्ति। विविदिशन्ति नाम वेत्तुम् इच्छन्ति, न तु विदन्ति इति भामतीकाराणां वाक्यं वर्तते। अनन्तरम् अग्रे तत्रैव पङ्क्तौ ते वदन्ति कि वस्तुतः प्रधानस्यापि वेदनस्य प्रकृत्यर्थतया शब्दतो गुणत्वात् इच्छायाश्च प्रत्ययार्थतया प्राधान्यात् प्रधानेन च कार्य संप्रत्ययात् इति। वस्तुतः अत्र एते आचार्याः वदन्ति कि वस्तुतः अत्र ज्ञानं प्रधानं वर्तते, कि तमेतम् आत्मानं वेदानुवचनेन नाम ब्राह्मणा विविदिशन्ति इत्यत्र ज्ञानं प्रधानं वर्तते। तथापि प्रकृत्यर्थ प्रत्ययार्थयोः मध्ये प्रत्ययार्थस्य प्राधान्यं स्वीक्रियते। अतः अत्र विविदिशन्ति तर्हि अत्र सन् प्रत्ययः वर्तते। अतः सन् प्रत्ययार्थस्य इच्छारूपस्य अत्र प्राधान्यं वर्तते। अनन्तरं यः नाम प्रत्यय नाम अनन्तरं यः प्रकृत्यर्थः वर्तते वेदनम्, अतः विदर्थस्य ज्ञानरूपस्य अत्र अप्राधान्यं वर्तते। अपि च प्रधानेन सह वाक्यान्तर्गतानां पदान्तराणां सम्बन्धः भवति इति इच्छया सह एव यज्ञेन इत्यस्य सम्बन्धः वर्तते, न तु विद्यया सह सम्बन्धः वर्तते। एवं कृत्वा एते भामतीकाराः अत्र कर्मणां विविदिशार्थत्वम् अत्र वदन्ति। अपि च एते आचार्याः वदन्ति यत् भाष्यकाराः अपि एतादृशमेव अर्थम् उक्तवन्तः भाष्येऽपि। यथा भाष्यपङ्क्तिः तत्र एवं वर्तते, विद्यासंयोगात् प्रत्यासन्नानि विद्यासाधनानि शमादीनि विविदिशा संयोगात् तु वा क्षेत्राणि यज्ञादीनि इति विवेक्तव्यम् इति। अतः एते वदन्ति कि ज्ञानस्य उत्पत्तो कर्मापेक्षा विद्यते। कथं? विविदिशा उत्पादद्वारा। अतः श्रुतिः अपि विविदिशन्ति इति यदा क्रियापदस्य प्रयोगं करोति तदा कथं विविदिशन्ति? तदा यज्ञेन इति श्रुतिः वदति। अतः एते भामतीकाराः अत्र वदन्ति कि यज्ञादीनि अत्र विविदिशायां विनियुञ्जानः न जुह्वति इत्यादिवद् अपूर्वम् येषां रूपम् उत्पादयितुम् अर्हति। न च तत्रापि नैयमिकाग्निहोत्रे मासविधिर्न अपूर्व अग्निहोत्रोत्पत्तिः इति साम्प्रतं होम एव साक्षात् विधिश्रुतेः। कालस्य च अनुपादेयस्य अविधेयत्वात् काले हि कर्म विधीयते न कर्मणि काल इति उत्सर्गः। इह तु विविदिशायां विधिश्रुतिः न यज्ञादो इति भामतीकाराणां तत्र वाक्यं वर्तते। नाम तर्हि एतेन वाक्येन किं ज्ञायते? तर्हि एतेन वाक्येन यज्ञादीनां विविदिशार्थत्वपक्षः भामतीकाराणां सम्मतः इति ज्ञायते।
अपि च बहुत्र एवं भवतूनां शब्दापरोक्षवादः अस्ति वा, कर्मणां विविधिषार्थत्वं वर्तते वा, विद्यार्थत्वं वर्तते, एतादृशाः ये विषयाः वर्तन्ते नाम तेषां विषयाणां साक्षात् पञ्चपादिकाकाराणाम् अयं पक्षः वर्तते, भामतीकाराणाम् अयं पक्षः वर्तते, एतादृशः साक्षात् तु भामत्यां वा पञ्च न लिखितं भवति, किन्तु ये टीकाकाराः ते अस्मान् एवं सूचयन्ति तर्हि एतावता प्रबन्धना कर्मणः विविदिषा, विदिशायाः विद्या, अनन्तरं विद्यायाः ब्रह्मप्राप्ति इति कश्चन क्रमः आगतः। नाम कर्मद्वारा विविदिषा जायते, विविदिषाद्वारा विद्या ज्ञानस्य उत्पत्तिः, अनन्तरं विद्याद्वारा ब्रह्मप्राप्ति इति कश्चन क्रमः आगतः वर्तते। अतः इदानीं पश्यन्तु अत्र कि विविदिषा अत्र यद्यपि साक्षात् ब्रह्मप्राप्तेः कारणं न भवति, अतः न वा एतस्याः विविदिषायाः साक्षात् पुरुषार्थत्वं वर्तते, तथापि विद्याप्राप्तिं द्वारीकृत्य एषा विविदिषा ब्रह्मप्राप्तेः कारणं भवति इति तस्य गौणत्वेन पुरुषार्थत्वं स्वीकर्तुं शक्यते। अतः अस्मिन् मते नाम कर्मणां विविदिषार्थत्वम् एतस्मिन् मते यावत्पर्यन्तं विद्या न उदेति, विद्या ज्ञानस्य उत्पत्तिः न भवति, तावत्पर्यन्तं शमदमादिकम् एतत् सर्वमपि साधनम् अनुष्ठेयं भवति इति। कर्म तु विविदिषा उदयपर्यन्तम् अनुष्ठेयम् इति विवेकः इति एकः पक्षः, नाम कर्मणां कदा पर्यन्तम् अनुष्ठानं करणीयम् इति विषये अत्र कश्चन एकः विवेकः जायते। अत्र एतदपि ज्ञातव्यं भवति कि विविदिषानां कर्मणां विविदिषायाम् उपयोगः वर्तते, विविदिषानां वेत्तुम् इच्छा। अतः विविदिषा तावत् द्विविधा भवति। प्रथमा या विविदिषा वर्तते सा विद्यां प्रति उन्मुखता रूपा भवति। द्वितीया या वर्तते सा विद्यायां रुचिरूपा भवति। तत्र विद्यायां रुचिरूपा या विविदिषा वर्तते सा विविदिषा एव यज्ञादिफलम् इति वक्तव्यम्। अपि च विद्यां प्रति उन्मुक्ता रूपा या विविदिषा वर्तते सा तु यज्ञाद्यनुष्ठानात् पूर्वमपि स्थातुं शक्नोति। तस्मात् किम् आयातमत्र कि यज्ञाद्यनुष्ठानात् प्राक् विद्यां प्रति उन्मुक्ता रूपायाः अथवा उन्मुक्ता रूपायां विविदिषायां सत्यामपि विद्यायां रुचिरूप विविदिषार्थत्वं यज्ञाद्यनुष्ठानं निष्फलं तु नास्ति। अतः नाम एतेषां कर्मणां यावत्पर्यन्तं नाम विद्यायाः उत्पत्तिः न भवति तावत्पर्यन्तम् एतेषां कर्मणाम् अनुष्ठानं कर्तुं शक्यते, तानि कर्माणि न निष्फलानि वर्तन्ते इति। इदानीं भामतीकाराणां कर्मविषये एषः यः उपयोगः वर्तते, कर्मणाम् एषः यः विनियोगः वर्तते, तर्हि विवरणमते कथम् अस्ति तदेकं वयं पश्यामः। ततः परं वस्तुतः भामतीकाराणाम् अयं यः पक्षः वर्तते सः पक्षः कथं विवरणपक्षात् भिन्नः वर्तते तत् किञ्चित् ज्ञातुं शक्यते। विवरणकारः तु एवं वदन्ति कि कर्मणां साक्षात् विद्यार्थत्वं वर्तते, अनन्तरं पञ्चपादिका विवरणे एषः यः विषयः वर्तते सः भूयान् विस्तृतः वर्तते। ते एवं वदन्ति कि सर्वाण्येव कर्माणि उत्पत्तिविधिविहितानि, एतानि यानि कर्माणि वर्तन्ते तानि कर्माणि ब्रह्मानुभवकामः यज्ञादीनि अनुतिष्ठेत इत्यधिकारान्तरविधिविधेयानि भविष्यन्ति इत्याह विविदिशन्ति यज्ञेन दानेन इत्यादिना। कथं तर्हि पञ्चपादिकाकाराणाम् इमानि वाक्यानि वर्तन्ते। ते एवं वदन्ति
कि आत्मतत्त्वापरोक्षानुभवस्तावत् इष्यमाणतया स्वर्गादिवत् भावना साध्यः अवगम्यते पुरुषार्थत्वात्। तत्र यज्ञादीनाम् इच्छोपसर्जनतया आख्यात अभिहित भावनाकरणतया अवगतानां साध्येनेव अन्वयात् यज्ञादीनि ब्रह्मानुभव साधनानि अवगतानि। अतश्च आत्मानुभव कामो यज्ञादीनि अनुतिष्ठेत इति विधिः परिणम्यते इति पंचपादिकाकारः तत्र विवरणकारः तत्र वदन्ति। तर्हि नाम विवरणकाराणाम् इदं यद् वाक्यं वर्तते तस्य विवेकः कः न किम् अत्र अभिप्रेतं वर्तते तर्हि एवम् अवगन्तुं शक्यते। ते एवं वदन्ति विवरणमते लिङ्गतव्यादिभिः विधिप्रत्ययैः इष्टसाधनता बोधो जायते। कथं तद्यथा यजेत इत्यस्य यागद्वारा इष्टसाधनं कुर्यात् इत्यर्थः लभ्यते। एवं च स्वर्गकामः इत्यनेन ज्ञाप्यते कि तत्र यद्यपि स्वर्गशब्दस्य अर्थतः प्राधान्यं संबध्यते, एवं च इष् इति भवति न तु इच्छा प्रधाना। समभिव्याहारे इष्यमाणस्येव प्राधान्यं न तु इच्छायाः इति विशेषन्यायेन सामान्यन्यायस्य बाधो भवति। तस्माद् एते वदन्ति विविदिषास्थले अपि विद्यायाः एव प्राधान्यम् इति कर्मणा सह विद्यायाः अन्वयः युक्तः न तु विविदिषया सह फलितार्थः इति एते वदन्ति। इदानीमत्र एका शङ्का एव भवति, कथं तर्हि एते वदन्ति पश्यन्तु, एवं सति विद्योदयपर्यन्तं कर्मानुष्ठानप्रसङ्गः आगतः वर्तते। तर्हि त्यजतैव हि तज्ज्ञेयम्, अर्थात् यः सर्वाणि कर्माणि त्यजति तेन ब्रह्म ज्ञेयम् इत्यादि श्रुतो उक्तस्य कर्मत्यागरूपसन्न्यासस्य विद्यासाधनत्वं पीड्येत इति शङ्का अत्र आगच्छति। अत्र उच्यते, अत्र समाधानम् एवं दीयते कि आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते, योगारूढस्य तस्यैव शमः कारणमुच्यते कि इत्यादि भगवद्वचनात् यावद् विविदिषा रूपा प्राक् प्रवणता ध्याननिष्ठा न उदेति तावद् एव चित्तशुद्ध्यर्थं कर्म अनुष्ठेयम्, तदनन्तरं सन्न्यासः अवलम्बनीयः इति गम्यते। अयमेव अर्थः वयं यदि नैष्कर्म्यसिद्धोऽपि पश्यामः तर्हि तत्रापि एतादृश एव अर्थः प्रकटितः वर्तते। तत्रापि एते नैष्कर्म्यसिद्धिकाराः वदन्ति कि प्रणवतां बुद्धेः कर्माण्युत्पाद्य शुद्धितः कृतार्थान्यस्तम् आयान्ति प्रावडन्ते घना इव इति। अतः कर्मणः कार्यं चित्तशुद्धि वैराग्य प्रत्यक प्रवणता जनन पर्यन्तमेव कर्मणः कार्यं वर्तते। यदा तु प्रत्यक प्रणवता उत्पन्ना भवति तदा कर्म संन्यासः एव कर्तव्यः। एवं कर्माणि यानि वर्तन्ते तानि कर्माणि वैराग्यं विविदिषादिकां प्रत्यक प्रणवतां च उत्पाद्य तानि कर्माणि निवर्तन्ते, एतादृशः अर्थः आयाति। इदानीं पुनः अत्र एका शङ्का वर्तते, यदि विद्यार्थं कर्म अनुष्ठेयम्, अयं यः पक्षः वर्तते
तर्हि अस्मिन् पक्षे विविदिषापर्यन्तं कर्मणः अनुष्ठेयत्वे विविदिषार्थं कर्म अनुष्ठेयमिति यत् मतं वर्तते, तस्मात् मतात् किम् एतस्य मतस्य वैशिष्ट्यम् अथवा कथम् अत्र पार्थक्यमस्ति इति वक्तव्यम्। तर्हि नाम यद्यपि कि तर्हि अत्र एवं नाम पार्थक्यम् एवं प्रदर्शयितुं शक्यते कि यद्यपि उभयमतेपि नाम भामतीमते विवरणमते उभयमतेपि विविदिषापर्यन्तं कर्मणः अनुष्ठेयम् इति तु समानं वर्तते। अतः उभयमतेपि विविदिषापर्यन्तं कर्मणः अनुष्ठेयत्वम् अनुष्ठानदृष्ट्या तु तत्र भेदः नास्ति, किन्तु फलदृष्ट्या अत्र भेदः अस्त्येव। कथं फलदृष्ट्या भेदः वर्तते? तर्हि तद् एवम् अत्र विवक्तुं शक्यते कि विद्यार्थं कर्म अनुष्ठेयम्, नाम विवरणकाराणां यद् मतं वर्तते विद्यार्थं कर्म अनुष्ठेयम् इति मते विद्यायाः या द्वारभूता विविदिषा, तस्याः विविदिषायाः उत्पत्त्यनन्तरं यद्यपि कर्मत्यागः भवति, तथापि यानि श्रवण मनन निदिध्यासनरूपाणि साधनानि तानि तु मुक्तिरूपफलोत्पादनपर्यन्तं पर्यवस्यन्ति। अतः तेषां श्रवणादीनां तु साधनानाम् उपकारकत्वेन कर्म विद्यायाः उत्पादकं भवति। विविदिषार्थं कर्म इति मते नाम भामतीकाराणां यद् मतं वर्तते कर्माणि विविदिषार्थानि, अतः विविदिषार्थं कर्म इति मते तु श्रवणादि प्रवृत्ति जनन समर्थम इच्छामात्रं सम्पाद्य तत्कर्म निवर्तते। तथा च किम् आयातं? तर्हि तथा च विविदिषायामपि श्रवणलाभस्य अवश्यं भावित्व अभावात् कर्मणः न अवश्यं विद्योत्पादकत्व नियमः। एवं रूपेण एतानि यानि कर्माणि यानि वर्तन्ते तेषां कर्मणां विद्यार्थम् उपयोगः अथवा विविदिषार्थम् उपयोगः इति यः सूक्ष्मः विचारः वर्तते, तादृश सूक्ष्मविचारे भामतीकाराः अत्र कर्मणां विविदिषार्थत्वं ते अङ्गीकुर्वन्ति। एवं रूपेण यावत्पर्यन्तं नाम विविदिषा न जायते तावत्पर्यन्तम् इमानि यानि कर्माणि वर्तन्ते तानि कर्माणि अनुष्ठेयानि इति भामतीकाराणां सः पक्षः अत्र आगच्छति। एवं रूपेण एतानि यानि कर्माणि वर्तन्ते, अपि च यत्र यत्र श्रुतिषु कर्मणाम् उपदेशः कृतः वर्तते कुर्वन्नेवेह कर्माणि इति श्रुतिद्वारा, अथवा अन्यत्रापि कर्म यद् भवति तत् कर्म चित्तशुद्धिद्वारा ज्ञानोत्पत्तिं जनयन्ति। अतएव कायेन मनसा वाचा केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये इति भगवद्गीतायाः यद् वचनं वर्तते तदपि अत्र संगच्छते। अपि च युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठकीं, यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः इति यद् भगवद्गीतायाः यद् वचनं वर्तते तदपि अत्र संगच्छते। अपि च भाष्यकारः अपि वस्तुतः अत्र विवेकचूडामणो अथवा अन्यत्रापि कर्मणां कथम् उपयोगः वर्तते तद् उक्तवन्तः। यथा भाष्यकारः तत्र केनोपनिषद भाष्ये उपोद्घात भाष्ये ते उक्तवन्तः कि सकामस्य तु ज्ञानरहितस्य केवलानि श्रौतानि स्मार्तानि च कर्माणि दक्षिणमार्गप्रतिपत्तये पुनरावृत्तये च भवन्ति इति। अतः कर्मणां यद् एवं रूपेण चित्तशुद्धिद्वारा ज्ञानकारणत्वं यद् उक्तं वर्तते तद् यदा उच्यते तदा मनसेवानुद्रष्टव्यम् अथवा दृश्यते त्वग्रया बुद्ध्या इत्यादिभिः श्रुतिभिः
आत्मदर्शने मनसः यत् कारणत्वं यद् मनसः यत् करणत्वं यद् उक्तं भवति तत् करणत्वमपि अत्र सङ्गतं भवति। एवं रूपेण भामतीकारैः नाम तत्र भामती निबन्धने तु एतेषां कर्मणां उपयोगः यः विविदिषार्थं यः उपयोगः वर्तते तद्विषये भूयान् तैः विस्तारः कृतः वर्तते। एतादृश भामतीमतम् अत्यन्तं नाम अल्पे समये अपि च अत्यन्तं मम यथा ज्ञानं वर्तते तथा कथं केवलम् एकः एव विषयः वर्तते कि कर्मणाम् उपयोगः कः। इदानीं कर्मणां भेदाः, तेषां कर्मणां प्रकाराः, कर्मणां फलानि, एते तु विषयाः अपि तत्र भामत्यां वा वाचस्पतिमिश्रैः तत्तत् ग्रन्थैः एते विषयाः निरूपिताः वर्तन्ते। तथापि एतेषां कर्मणां वेदान्तदर्शने अथवा वेदान्तदर्शने यत् ज्ञानम् एकमात्रमेव मोक्षस्य साक्षात् साधनम् अस्ति, तथापि कर्मणां कथम् उपयोगः वर्तते, कुत्र पर्यन्तं कर्मणाम् उपयोगः वर्तते, नाम अपि च कर्माणि कदा पर्यन्तम् अनुष्ठेयानि, एतादृशः यः विचारः वर्तते सः मया अत्र अत्यन्तं मम अल्पज्ञानेन अत्र विषयः प्रस्तुतः वर्तते। मम कृते एतादृशः अवसरः भवद्भिः प्रदत्तः वर्तते। अतः तत्र भवतः सर्वान् अपि अहं प्रणिपत्य अपि च अत्र उपस्थितान् सर्वान् अपि विदुषः नमस्कृत्य अहम् अत्रैव मदीय वाग्व्यापारात् विरमामि। श्रीगुरुभ्यो नमः। सर्वेभ्यो नमो नमः। Thank you very much, Dr. Acharya. That was a wonderful exposition of a topic धन्यवादः। which was not taken up by the other speakers. It is the question of karma within Vachaspati Mishra's exposition of Shankara Bhashya through his Bhamati. The topic was dealt in three parts, I should say. The first part was what actually the sutras say, Brahma Sutras say, and how Shankara Bhashya actually takes it up, and how Vachaspati Mishra continues the thinking within the Shankara Bhashya. And Dr. Acharya was justifiably, he was also bringing up evidences from many Shrutis, multiple Shrutis from the Shruti Vakyas and many Shruti evidences for the approach that is followed by Shankara and also continued by Bhamatikara. And then he, very interestingly, he went to Smritis also, like Mahabharata, and showed evidences from Mahabharata and other Smritis also, that the position that karma cannot lead to liberation, karma cannot lead to moksha, is agreed upon by all the Shrutis and including some of the Smritis. So the position taken by Shankara in his Bhashya and Bhamati in his Vyakhya are very much tenable as far as the Shruti and Smriti position is concerned. But later, in the second part, when he wanted to show the approach of Bhamati towards what is the purpose of karmas, then he, at that stage, he took up the contrast between Vivarana approach and Bhamati approach with regard to this position. And there, he was so meticulous and objective that he showed that as far as the desire to know, desire to learn, that is expected to be generated from the karmas is concerned, both Vivarana and Bhamati agree with each other. There is no difference of opinion. But Vivarana has another addition. It says that it creates the purpose of Vidya also. Vidyartha also is agreed upon by Vivarana. That purpose of Vidyartha, the Arj for Vidya, is not agreed upon by Bhamati. It only says that it creates only Vividisha. To that extent only it agrees. And then what is the purpose of karmas if it creates Vividisha? Does it necessarily lead to moksha?
Then, taking up evidences from Bhagavad Gita and other sources, Dr. Acharya shows that Bhamatikara also takes help from these Shruti Vakyas and other sources and even Bhagavad Gita, and establishes that the very karmas only lead to the karma sannyasa thinking. So that Vividisha only leads to the thinking of karma sannyasa, to the approach of karma sannyasa. So that is what, that karma sannyasa is what actually ultimately leads to moksha, is the approach of Bhagavad Gita and other Shruti Vakyas. So with all this, he shows that the role of karma is positively established, first of all, because it is stipulated by the Shruti that karmas have to be performed. There is no other way. But what? But that is not the end in itself. In what ways they lead to moksha? The approach of Brahma Sutras and Shankara Bhashya is very well established by Bhamati in a way completely different from, to some extent different from, Vivarana approach that was very well established by Dr. Acharya. Thank you very much, Dr. Acharya ji. Namaste.